अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्वभाराशिंशागराभ्यां दौर्भाग्यदावामुदमालिकाभ्यां दूरीकृतानं रविपतिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् तथाययो श्रीपतितां समीयो कदाचिदप्याशु दरिद्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् आलीकनीकाशपदाकृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाकीस्तततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नृपालिमौलिरजरत्नकान्ति सरिद्विराजनशकन्यकाभ्यां नृपद्मनाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरं पराभ्यां तापात्रयाहीन्द्रकगीश्वराभ्यां जद्याग्निसंशोषणवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमादवाङ्घ्रिस्थिरमर्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वाचापराणामखिलेष्टकाभ्यां स्वाहा सहायाक्षदुरन्तराभ्यां स्वान्तः च भावपदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिसर्परजगारुडाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां मोक्षप्रदाभ्यां धृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववाराशिंशागराभ्यां दौर्भाग्यदावामुदमालिकाभ्यां दूरीकृता रविपतिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् तदाययो श्रीपतितां समीयो कदाचिदप्याशु दरिद्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् प्रापैकनीकाशपदाकृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाकीर्षकतिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कालिमौलिरजरत्नकान्ति सरिद्विराजनशकन्यकाभ्यां
नृपान् वदाम्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्याम् आपान्धकारार्कपरां पराम्यां तापत्रयाहीन्द्रकवीश्वराम्यां ज्ञान्याख्यसंशोषणवाम्यां नमो नमः श्रीगुरुपादुकाभ्याम् क्षमानिषट्कप्रदवै भवाम्याम् समानिधानव्रतदीक्षिताम्याम् रमानवाङ्ग्रे स्थिरभक्तिकाम्याम् नमो नमः श्रीगुरुपादुकाभ्याम् स्वाचापराणामखिलेष्टकाभ्याम् स्वाहा सहायाक्षदुरन्धराम्याम् स्वान्ता च भावा पदपूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्पव्रजगारुडाभ्याम् विवेकवैराग्यनिधि प्रदाभ्याम् बोधप्रदाभ्याम् कृतमोक्षताभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् अन्तसंसारसमुद्रतार नौकायिताभ्याम् गुरुभक्तिताभ्याम् वैराग्यसाम्राजः पूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववाराशिनिशाकराम्याम् दुर्भाग्यदावामुदमालिकाम्याम् दूरीकृतानां प्रविपातिताम्याम् नमो नमः श्रीगुरुपादुकाभ्याम् तथाययो श्रीपतितां समीयो कदाचिदप्याशु नरेन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कालीकनीकाशपदा कृताभ्याम् नानाविमोहादिनिवारिकाभ्याम् नमाञ्जनाभीष्टप्रति प्रदाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् बालमौळि भुजरत्नकान्ति सरिद्विराजशकन्यकाभ्याम् नृपन्वनाम्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्याम् आपान्धकारार्कपरां पराम्यां तापत्रयाहीन्द्रकवीश्वराम्यां जाड्याग्निसंशोषणवाडवाम्यां नमो नमः श्रीगुरुपादुकाभ्याम् क्षमानिषट्कप्रदवै भवाम्याम् समानिधानव्रतदीक्षिताम्याम् रमानवाङ्ग्रे स्थिरभक्तिकाम्याम् नमो नमः श्रीगुरुपादुकाभ्याम् स्वाचापराणामखिलेष्टकाभ्याम् स्वाहा सहायाक्षदुरन्धराम्याम् स्वान्ता च भावा प्रदपूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्पव्रजगारुडाभ्याम् विवेकवैराग्यनिधि प्रदाभ्याम् बोधप्रदाभ्याम् कृतमोक्षताभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् नमो नमः
श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां